ॐ श्री गणेशाय नमः। अथ श्री लक्ष्मी नारायण कवचम्। श्री भैरव उवाच अधुना देवी वक्ष्यामि लक्ष्मी नारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान्। यस्य धारणमात्रेण ब्रह्मा लोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः। सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः। वायुश्च बलवान् लोके वर्णो यादसाम्पतिः। कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः। यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान्। जघान रावणादिश्च किं वक्ष्येऽहमतः पराम्। कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः। त्रिष्टुप्छन्दो देवता च लक्ष्मी नारायणो मतः। रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी। भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्री लक्ष्मी नारायण कवचस्य शिवऋषिः त्रिष्टुप्छन्दः। श्री लक्ष्मी नारायण देवता श्रीं बीजां ह्रीं शक्तिः। ॐ कीलकां भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानं पूर्णेन्दुवदनं पीता वसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहां। ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। हसौ नेत्रेवता लक्ष्मी गोविन्दो जगदाम्पतिः। ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहुमे पातु लक्ष्मी गदाग्रजः। नमः पार्श्वो सदा पातु लक्ष्मी नन्दैकनन्दनः। आं आं इं इं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हसौ लक्ष्मी नृसिंहकः। ॐ ॐ अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरु लमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे
असौ लक्ष्मी गदाधरः सां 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 हां पादुगुल्फौ ह्रीं श्रीं लक्ष्मीरथाङ्गभृत् लङ्क्षः पादो सदा पातु मूलं लक्ष्मीसहस्रपात् ङं ङं क्लं नं मं मे पातु लक्ष्मीशः सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्नि वह्नो सदावतु यमो मां दक्षिणे पातु नैऋत्यां निरतिश्य मां वरुणः पश्चिमेव्यान्मां वायव्येवतु मां मरुत् उत्तरे धनदः पाया ईशान्यामीशरोवतु वज्रशक्तिदण्डखड्गा पाशयष्टि ध्वजाङ्किता शशूला सर्वदा पान्तु दिगीषा परमार्थदा अनन्तः पात्वधो नित्य मूर्ध्नि ब्रह्मावतास्य मां दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरोऽवतात्सायं निषादो नरसिंहकः सङ्कर्षणो अर्धरात्रिव्यात् प्रभाते व्यात् त्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनस्य सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं ह्सौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौर रिपुतः पायस्य मां केशवः ह्रीं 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 हः हाहसौ हसहसौ वह्नेर्वर्तान्माधवः ह्रीं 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 जलपर्वताग्नि भयतः पायादनन्तो विभुः श्रीं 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 सससाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इदीदं कवचं दिव्यं वज्रपञ्जरकाभिधां लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदां सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीशवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदेवौकशां दशवारं पठेद्रात्रौ रतान्ति वैष्णवोत्तमः स्वप्ने वरप्रदं पश्ये लक्ष्मीनारायणं सुधिः त्रिसन्ध्यं यः पठे नित्यं कवचन्मन्मुखोद्दितां स याति परमं धाम वैष्णवं वैष्णवीश्वरः महाचीनपदस्तूपी यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं च साधकः गन्धाष्टकेन विलक्षित द्रवो भूर्जी जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेत् गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरान् रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृत्वत्सा च याङ्गना सा बन्धीयान् कण्ठदेशे लभेत् पुत्रान् चिरायुषः गुरुपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपान् वर्णलक्षपुरश्चर्या फलमवाप्नोति साधकः बहुनोक्तेन किं देवी कवचास्य पार्वती विनानेन सिद्धिस्यान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वा तत्त्वं परात्परं
अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्मा गोपनीयं स्वयोनिवत् अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मा लोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च बलवान् लोके वर्णो यादसाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादिश्च किं वक्ष्येऽहमतः पराम् कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः ॐ अस्य श्री लक्ष्मीनारायणकवचस्य शिवऋषिः त्रिष्टुप्छन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजां ह्रीं शक्तिः ॐ कीलकां भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः अथ ध्यानम् पूर्णेन्दुवदनं पीता वसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहां ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः हसौ नेत्रे वता लक्ष्मी गोविन्दो जगदाम्पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखां सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहुमे पातु लक्ष्मी गदाग्रजः नमः पार्श्वो सदा पातु लक्ष्मी नन्दैकनन्दनः अं आं इं इं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हसौ लक्ष्मी नृसिंहकः ॐ ॐ अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः टं ठं डं ढं कटिं पातु नारायणाय नायकः
तां थां दां धां पातु चोरु लमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातु जङ्घे असौ लक्ष्मी गदाधरः सां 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 हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत् लङ्क्षः पादो सदा पातु मूलं लक्ष्मी सहस्रपात् ङं क्लं नं मं मे पातु लक्ष्मी सह सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्नि वह्नौ सदावतु यमो मां दक्षिणे पातु नैऋत्यां निरतिश्य मां वरुणः पश्चिमेऽव्यान्मां वायव्येवतु मां मरुत् उत्तरे धनदः पाया ईशान्यामीशरोऽवतु वज्रशक्तिदण्डखड्गा पाशयष्टि ध्वजाङ्किता शशूला सर्वदा पान्तु दिगीषा परमार्थदा अनन्तः पात्वधो नित्य मूर्ध्नि ब्रह्मावताश्च मां दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरोऽवतात्सायं निषादो नरसिंहकः सङ्कर्षणो अर्धरात्रिव्यात् प्रभाते व्यात् त्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनस्य सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं हसौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौर रिपुतः पायस्य मां केशवः ह्रीं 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 हः हाहसौ हसहसौ वह्नेर्वतान्माधवः ह्रीं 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 जलपर्वताग्नि भयतः पायादनन्तो विभुः श्रीं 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 सससाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इदीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीशवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदेवौकशां दशवारं पठेद्रात्रौ रतान्ति वैष्णवोत्तमः स्वप्ने वरप्रदं पश्ये लक्ष्मीनारायणं सुधिः त्रिसन्ध्यं यः पठे नित्यं कवचन्मन्मुखोद्दितां स याति परमं धाम वैष्णवं वैष्णवीश्वरः महाचीनपदस्तूपी यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं च साधकः गन्धाष्टकेन विलक्षित द्रवो भूर्जी जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेत् गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरान् रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृत्वत्सा च याङ्गना सा बन्धीयान् कण्ठदेशे लभेत् पुत्रान् चिरायुषः गुरुपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपान् वर्णलक्षपुरश्चर्या फलमवाप्नोति साधकः बहुनोक्तेन किं देवी
कवचस्य पार्वती विनानेन सिद्धिस्यान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वां परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्मा गोपनीयं स्वयोनिवत् अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मा लोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च बलवान् लोके वर्णो यादसाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादिश्च किं वक्ष्येऽहमतः पराम् कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः ॐ अस्य श्री लक्ष्मीनारायणकवचस्य शिवऋषिः त्रिष्टुप्छन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजां ह्रीं शक्तिः ॐ कीलकां भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः अथ ध्यानम् पूर्णेन्दुवदनं पीता वसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहां ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः हसौ नेत्रे वता लक्ष्मी गोविन्दो जगदाम्पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखां सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहुमे पातु लक्ष्मी गदाग्रजः नमः पार्श्वो सदा पातु लक्ष्मी नन्दैकनन्दनः आं आं इं इं पातु वक्षु ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ल्रीं ल्रीं ऐं ऐं पातु पृष्ठां हसौ लक्ष्मी नृसिंहकः ॐ ॐ अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कं खं गं घं गुदं पातु
श्रीं लक्ष्मीकैटभान्तकः चं छं जं झं पातु शिश्नां लक्ष्मी लक्ष्मीश्वरः प्रभुः टं ठं डं ढं कटिं पातु नारायणाय नायकः तं थं दं धं पातु चूरु लमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातु जङ्घे असौ लक्ष्मी गदाधरः सं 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 हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत् लङ्क्षः पादो सदा पातु मूलं लक्ष्मी सहस्रपात् ङं क्लं नं मं मे पातु लक्ष्मी सह सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्नि वह्नौ सदावतु यमो मां दक्षिणे पातु नैऋत्यां निरतिश्य मां वरुणः पश्चिमेऽव्यान्मां वायव्येवतु मां मरुत् उत्तरे धनदः पाया ईशान्यामीशरोवतु वज्रशक्ति दण्डखड्गा पाशयष्टि ध्वजाङ्किता शशूला सर्वदा पान्तु दिगीषा परमार्थदा अनन्तः पात्वधो नित्य मूर्ध्नि ब्रह्मावताश्च मां दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरोऽवतात्सायं निषादो नरसिंहकः सङ्कर्षणो अर्धरात्रिव्यात् प्रभाते व्यात् त्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनस्य सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं हसौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौर रिपुतः पायस्य मां केशवः ह्रीं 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 हः हा हसौ हस हसौ वह्नेर्वतान्माधवः ह्रीं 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 जलपर्वताग्नि भयतः पायादनन्तो विभुः श्रीं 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 सससाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इदीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीशवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदेवौकशां दशवारं पठेद्रात्रौ रतान्ति वैष्णवोत्तमः स्वप्ने वरप्रदं पश्ये लक्ष्मीनारायणं सुधिः त्रिसन्ध्यं यः पठे नित्यं कवचन्मन्मुखोद्दितां स याति परमं धाम वैष्णवं वैष्णवीश्वरः महाचीनपदस्तूपी यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं च साधकः गन्धाष्टकेन विलक्षित द्रवो भूर्जी जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेत् गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरान् रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृत्वत्सा च याङ्गना सा बन्धीयान् कण्ठदेशे
लभेत् पुत्रान् चिरायुषः गुरुपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपान् वर्णलक्षपुरश्चर्या फलमवाप्नोति साधकः बहुनोक्तेन किं देवी कवचास्य पार्वती विनानेन सिद्धिस्यान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वां परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्मा गोपनीयं स्वयोनिवत् अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मा लोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च बलवान् लोके वर्णो यादसाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादिश्च किं वक्ष्येऽहमतः पराम् कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः ॐ अस्य श्री लक्ष्मीनारायणकवचस्य शिवऋषिः त्रिष्टुप्छन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजां ह्रीं शक्तिः ॐ कीलकां भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः अथ ध्यानम् पूर्णेन्दुवदनं पीता वसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहां ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः हसौ नेत्रे वता लक्ष्मी गोविन्दो जगदाम्पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहुमे पातु लक्ष्मी गदाग्रजः नमः पार्श्वो सदा पातु लक्ष्मी नन्दैकनन्दनः आं आं इं इं पातु वक्षु ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः
ल्रीं ल्रीं ऐं ऐं पातु पृष्ठां हसौ लक्ष्मी नृसिंहकः। ॐ ॐ अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नां लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चूरु लमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे असौ लक्ष्मी गदाधरः। सं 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 हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लङ्क्षः पादो सदा पातु मूलं लक्ष्मी सहस्रपात्। ङं ङं क्लं नं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वह्नि वह्नौ सदावतु। यमो मां दक्षिणे पातु नैऋत्यां निर्दिश्य मां। वरुणः पश्चिमेव्यान्मां वायव्येवतु मां मरुत्। उत्तरे धनदः पाया ईशान्यामीशरोवतु। वज्रशक्तिदण्डखड्गा पाशयष्टि ध्वजाङ्किता। शशूला सर्वदा पान्तु दिगीषा परमार्थदा। अनन्तः पात्वधो नित्य मूर्ध्नि ब्रह्मावताश्च माम्। दश दिक्षु सदा पातु लक्ष्मी नारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरोऽवतात्सायं निषादो नरसिंहकः। सङ्कर्षणो अर्धरात्रिव्यात् प्रभाते व्यात् त्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनस्य सर्वतः। रणे राजकुले द्यूते विवादे शत्रुसङ्कटे। ॐ ह्रीं हसौः ह्रीं श्रीं मूलं लक्ष्मी नारायणोऽवतु। ॐ ॐ ॐ रणराजचौर रिपुतः पायश्च मां केशवः। ह्रीं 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 हः हा हसौ हस हसौ वह्नेर्वतान्माधवः। ह्रीं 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 जलपर्वताग्नि भयतः पायादनन्तो विभुः। श्रीं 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 सससाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इदीदं कवचं दिव्यं वज्रपञ्जरकाभिधं। लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदं। सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं। लक्ष्मीशवननं तत्त्वं परमार्थरसायनं। मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकशां। दशवारं पठेद्रात्रौ रतान्ति वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्ये लक्ष्मीनारायणं सुधिः। त्रिसन्ध्यं यः पठे नित्यं कवचन्मन्मुखोद्दितां। स याति परमं धाम वैष्णवं वैष्णवीश्वरः। महाचीनपदस्तूपी यः पठेदात्मचिन्तकः। आनन्दपूरितस्तूर्णं लभेत् मोक्षं च साधकः। गन्धाष्टकेन विलक्षित द्रवो भूर्जी जपन्मनुं। पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत्। धारयेत् गुटिकां मूर्ध्नि
लक्ष्मीनारायणं स्मरान् रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृत्वत्सा च याङ्गना सा बन्धीयान् कण्ठदेशे लभेत् पुत्रान् चिरायुषः गुरुपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपान् वर्णलक्षपुरश्चर्या फलमवाप्नोति साधकः बहुनोक्तेन किं देवी कवचास्यस्य पार्वती विनानेन सिद्धिस्यान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वां परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्मा गोपनीयं सयोनिवात् अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मा लोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च बलवान् लोके वर्णो यादसाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादिश्च किं वक्ष्येऽहमतः परम् कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः ॐ अस्य श्री लक्ष्मीनारायणकवचस्य शिवऋषिः त्रिष्टुप्छन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजां ह्रीं शक्तिः ॐ कीलकां भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः अथ ध्यानम् पूर्णेन्दुवदनं पीता वसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहां ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः हसौ नेत्रे वता लक्ष्मी गोविन्दो जगदाम्पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहुमे पातु लक्ष्मी गदाग्रजः नमः पार्श्वो सदा पातु
लक्ष्मीनन्दैकनन्दनः आं आं इं इं पातु वक्षु ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठां हसौ लक्ष्मी नृसिंहकः ॐ ॐ अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः टं ठं डं ढं कटिं पातु नारायणाय नायकः तं थं दं धं पातु चूरु लमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातु जङ्घे हसौ लक्ष्मी गदाधरः सं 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 हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत् लङ्क्षः पादो सदा पातु मूलं लक्ष्मी सहस्रपात् ङं ङं क्लं नं मं मे पातु लक्ष्मी सह सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्नि वह्नौ सदावतु यमो मां दक्षिणे पातु नैऋत्यां निर्दिश्य मां वरुणः पश्चिमेव्यान्मां वायव्येवतु मां मरुत् उत्तरे धनदः पाया ईशान्यामीशरोवतु वज्रशक्तिदण्डखड्गा पाशयष्टि ध्वजाङ्किता शशूला सर्वदा पान्तु दिगीषा परमार्थदा अनन्तः पात्वधो नित्य मूर्ध्नि ब्रह्मावताश्च मां दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरोऽवतात्सायं निषादो नरसिंहकः सङ्कर्षणो अर्धरात्रिव्यात् प्रभाते व्यात् त्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनस्य सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं हसौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौर रिपुतः पायश्च मां केशवः ह्रीं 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 हः हा हसौ हस हसौ वह्नेर्वतान्माधवः ह्रीं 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 जलपर्वताग्नि भयतः पायादनन्तो विभुः श्रीं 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 सससाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इदीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीशवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदेवौकशां दशवारं पठेद्रात्रौ रतान्ति वैष्णवोत्तमः स्वप्ने वरप्रदं पश्ये लक्ष्मीनारायणं सुधिः त्रिसन्ध्यं यः पठे नित्यं कवचन्मन्मुखोद्दितां स याति परमं धाम वैष्णवं वैष्णवीश्वरः महाचीनपदस्तूपी यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं च साधकः
गन्धाष्टकेन विलक्षित द्रवो भूर्जी जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेत् गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरान् रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृत्वत्सा च याङ्गना सा बन्धीयान् कण्ठदेशे लभेत् पुत्रान् चिरायुषः गुरुपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपान् वर्णलक्षपुरश्चर्या फलमवाप्नोति साधकः बहुनोक्तेन किं देवी कवचास्यस्य पार्वती विनानेन सिद्धिस्यान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वां परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्